दुर्शशद सङ्ग्रामपमृत्युविवर्जिता नश्यन्ति व्यादाय सर्वलूता विस्फोटकादाय। स्थावरणं जङ्गमं चैव कृत्रिमां कापि यद्वशम् अभिचारे सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचरा चैव जलजाचो मदिशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षाचारा घोराड किण्यच्च महबला ग्रहभूता पिशाचच्च यक्ष गन्धर्वराक्षसा ब्रह्मराक्षसवेताला कूष्मण्डा भैरवादया नश्यन्ति दर्शनस्तस्या कवचे हृदये संस्थिते मनोन्नतिर्भवे द्रोज्ञा सोजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्तशतीं चण्डितं कृत्वा तु कवचं पुरा यावत् भूमण्डलं दाते फले वनकाननं तव तिष्ठति मेध्यानां सन्दधि पुत्रपौत्रिकी देहन्ते परमं स्थानं यच्चुरौरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाय प्रसाददा लभते परमं रूपं शिवेन समग्नं वज्रे। ॐ इति देव्या कवचं सम्पूर्णम्।